ॐ गं गणपतये नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। अस्य श्रीविश्वावसुनामसंवत्सरस्य दक्षिणायणे हेमन्तऋतु पौषमासे शुक्लपक्षे अद्य षष्ठ्यां तिथौ वासराद्वासरस्तु भार्गववासरे अद्य दिवसनक्षत्रे पूर्वाभाद्रपदानक्षत्रे महानक्षत्रे मूलानक्षत्रे धनस्थिते श्रीसूर्ये कुम्भस्थिते चन्द्रे कर्कस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु सिद्धिनामयोगे तैतिलनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राद्धरते पापं योगाद्रोगनिवारणं करणात्कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत्। शुभं ब्रूयात्। लोकाः समस्ता सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम। स्वस्ति।